everyone. Today I'm going to sing Bhagavad Gita. Om Sri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Ada Dwadasodhyayaha Bhakti Yogaha Arjuna Vacha Evam Satata Yuktaye Bhakta Swambhari Upasate ये चाप्यक्षरमव्यक्तं तेषां के योग विक्तमाः श्रीभगवानुवाच मय्यावेशमनुये मां नित्ययुक्ता उपासते सत्रया परयोपेतः ते मे युक्ततमा मताः ये त्वक्षरमनित्येशं अव्यक्तं पर्युपासते सर्वद्रगमचिन्त्यं च कूटस्थमचलं ध्रुवं तन्नियमेन्द्रियग्रामं सर्वभूतसमबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैः सेरताः क्लेशोऽधिकतरस्तेषां मव्यक्ताव्यक्तचेतसां अव्यक्ता हि गते दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्ये मय्ययोगे वा मां ध्यायन्त उपासते तेषामहं समुद्धता मृत्युसंसारसागरात् भवानि मीनाक्षिरपासः मय्यावेशितचित्तसा मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यं समय्येव अत ऊत उन्न संशयः अद चित्तसमाधानं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तं धनञ्जयः अभ्यासेऽप्यसमर्थोषि मत्कर्मपमो भव मदत्तमपि कर्माणि कुर्वान् सिद्धिमवाप्यसे अतैतदप्यशक्तोषि तत्तं मद्योगमाश्रितः सर्वकर्मफलत्यागं त्यागो शान्ति निरन्तरम् श्रेयो हि ध्यानमभ्यासध्यानाद्यानं विशिष्यते ध्यानाकर्मफलत्यागं त्यागो शान्ति निरन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः स्मानोदिजते लोको लोकालोदिजते जयः हर्षमर्षभयोद्वेगैः रुक्तो यस्य च मे प्रियः अनपेक्ष शुचिर्दक्षः उदासीनो गतौ यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् ये स मे प्रियः समशत्रौ स्वमित्रे च तथा मानौ अमानयोः शीतोष्णसुखदुःखेषु समत्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो नेन केनचित् अनिकेतस्थिरमतिः भक्तिमान् ये प्रियोन्नरः ये तु दर्यामृतमिदं यतो तं पर्युपासते श्रद्धदाना मत्परमाः भक्ति
युक्तास्तेऽतीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः. हरिः ओम् तत्सत्. Bye everyone.